नमस्सर्वेभ्यः सुस्सायं च। अद्य सर्वदर्शने साङ्ख्यतत्त्वानि पठामः। साङ्ख्यदर्शनस्य प्रामाणिकग्रन्थः वर्तते ईश्वरकृष्णविरचिता साङ्ख्यकारिका। साङ्ख्यशब्दस्य व्युत्पत्तिः अस्ति सम्यक् ज्ञानं। ज्ञानं नाम ज्ञानम्। संख्यायाः इदं साङ्ख्यम् इत्यपि अस्ति। 25 तत्त्वानां ज्ञानं यत् तत् साङ्ख्यम् उच्यते इति महाभारते। दर्शनानि पुरुषार्थेषु मोक्षविषये प्रवृत्तानि सन्ति। साङ्ख्यम् आस्तिकदर्शनेषु पुरातनम् अथवा प्रथमं वर्तते। साङ्ख्यदर्शनस्य प्रवर्तकः कपिलमुनिः वर्तते। तस्य साङ्ख्यसूत्रं भवति। साङ्ख्ये मुक्तिः नाम विवेकज्ञानात् अर्थात् व्यक्त अव्यक्त विवेकज्ञानात् विवेकज्ञानं। विवेकज्ञानात् विवेकज्ञानमस्ति मुक्तिः साङ्ख्यदर्शने साङ्ख्यमते। विवेकज्ञानं नाम किं? व्यक्त अव्यक्त ज्ञानं विवेकज्ञानम् अस्ति। अर्थात् विविच्य ज्ञानं। व्यक्त अव्यक्तज्ञ विज्ञानात् मुक्तिः। अर्थात् 25 तत्त्वानि सन्ति खलु। तत्र व्यक्ततत्त्वमस्ति, अव्यक्ततत्त्वमस्ति, ज्ञतत्त्वमपि अस्ति। एतेषां सङ्कलनेन एव 25 तत्त्वानि भवन्ति। तत्र व्यक्ततत्त्वानि कानि, अव्यक्ततत्त्वानि कानि, ज्ञतत्त्वं किम् इति पश्यामः। तत्र आदौ 25 तत्त्वानि कानि इति ज्ञातव्यं। पश्यतु, तत्र प्रथमतत्त्वः पुरुषः अथवा चेतनः अथवा आत्मा अथवा ज्ञः। अर्थात् ज्ञतत्त्वं नाम पुरुषः। सः अत्रिगुणात्मिका वर्तते। त्रिगुणात्मिका नाम सत्त्वरज तमो सत्त्वगुण रजोगुण तमोगुणयुक्ता। अत्रिगुणात्मिका नाम एते गुणानि न सन्ति तत्र इत्यर्थः। द्वितीयतत्त्वं किं? प्रकृतिः अथवा इतोपि किमस्ति? प्रधानम् अथवा अव्यक्तम्। अर्थात् अव्यक्ततत्त्वमस्ति प्रकृतिः। अनन्तरं सा त्रिगुणात्मिका वर्तते। पुरुषः अत्रिगुणात्मकः वर्तते। प्रकृतिः त्रिगुणात्मिका वर्तते। सत्त्व रज तम गुणरूपा, जडरूपा अपि भवति प्रकृतिः। पुरुषसंयोगेन एव प्रकृतेः महदेव तृतीयतत्त्वं महत् उत्पद्यते। महत् इत्यस्य अपरनाम भवति बुद्धिः। बुद्धिः व्यक्तमस्ति। अर्थात् पुरुषः ज्ञतत्वमस्ति, प्रकृतिः अव्यक्ततत्त्वमस्ति। तदनन्तरं ये 23 तत्त्वानि सन्ति तानि सर्वाणि अपि व्यक्ततत्त्वानि सन्ति। महदारभ्य 23 तत्त्वानि सर्वाणि व्यक्ततत्त्वानि सन्ति। महतः अर्थात् बुद्धेः कः उत्पद्यते? अहङ्कारः उत्पद्यते। अहङ्कारः एव चतुर्थतत्त्वं वर्तते। अहङ्कारात् सात्विकरूपेण 11 इन्द्रियाणि उत्पद्यते। तामसरूपात् 5
तन्त्राणि उत्पद्यन्ते। एकादश इन्द्रियाणि नाम मनः, पञ्च ज्ञानेन्द्रियाणि, पञ्च कर्मेन्द्रियाणि च। तत्र पञ्च तन्मात्राणि नाम शब्द, रस, रूप, गन्ध, स्पर्शाः। पञ्चतन्मात्राः। तेषु एव कः उत्पद्यते? पञ्चमहाभूतानि उत्पद्यन्ते। शब्दतः आकाशः उत्पद्यते, गन्धतः पृथिवी उत्पद्यते, रूपतः तेजः उत्पद्यते, पुनः रसतः जलम् उत्पद्यते, इतोपि कः अस्ति? स्पर्शतः वायुः उत्पद्यते। तर्हि अन्ते केवलं उत्पादितवस्तूनि कानि? एकादश इन्द्रियाणि, पञ्चमहाभूतानि। एकादश अधिकं पञ्च चेत् षोडश तत्त्वानि। एते षोडश तत्त्वानि केवलं ते कस्मादपि उत्पद्यन्ते एव। अतः तेषां विकारः एव सन्ति। एते विकाराः एव सन्ति। महत् अहङ्कारः, पुनः पञ्च तन्मात्राणि। एते कस्मादपि उत्पद्यन्ते, एतस्मात् कमपि अन्ये उत्पद्यते। They are generated from someone and they generate some other persons. अतः एते विकृतिः प्रकृतिः अपि सन्ति। प्रकृतेः केवलम् उत्पादनमेव सम्भवति। प्रकृतिः कस्मादपि न उत्पद्यन्ते, केवलं प्रकृतेः महत् उत्पद्यते। इति कारणेन एतः प्रकृतिः भवति। एतः नास्ति, एषा प्रकृतिः भवति। महत् अहङ्कारः, पञ्च तन्मात्राः। एते प्रकृतिविकृतयः सन्ति। पञ्चमहाभूतानि, एकादश इन्द्रियाणि च केवलं विकृतयः सन्ति। एतदेव पञ्चविंशति तत्त्वानि भवन्ति। एतानि एव पञ्चविंशति तत्त्वानि भवन्ति। मुक्तिः नाम कैवल्यम्, अपवर्गः इति सर्वं साङ्ख्यतत्त्वे वदति। तत्त्वानां विविच्य ज्ञानम् उत भेदज्ञानमस्ति साङ्ख्यम्। तत्र व्यक्ततत्त्वानि कति सन्ति? 23 तत्त्वानि सन्ति। अव्यक्ततत्त्वमस्ति प्रकृतिः, ज्ञतत्त्वमस्ति पुरुषः। पुनः प्रकृतेः उत्पद्यमानानि 23 तत्त्वानि अपि त्रिगुणात्मकाः भवन्ति। दुःखनिवारणार्थमस्ति साङ्ख्यदर्शनस्य लक्ष्यं दुःखनिवारणमस्ति। तत्र दुःखत्रयं भवति। आध्यात्मिकदुःखम्, आधिभौतिकदुःखम्, आधिदैविकदुःखं च। आध्यात्मिकदुःखं नाम तेषु शारीरम् अर्थात् त्रिदोषवैषम्यनिमित्तं दुःखं भवति। वातपित्तकफरूपेण अस्माकं शरीरे कानि कानि दुःखानि उत्पद्यन्ते, ते सर्वे आध्यात्मिकं भवति। मानसमपि भवति दुःखम्। अरिषड्वर्गसम्बद्ध दुःखमपि आध्यात्मिकं भवति। आधिभौतिकदुःखं नाम मानुष, पशु, पक्षि, सरीसृप
पुष्पस्थावरनिमित्तं दुःखं भवति। आधिदैविकं दुःखं भवति यक्षराक्षसगन्धर्वविनायकाग्रहाद्यावेशनिबन्धनम् अथवा शीतोष्णवर्षादिनिमित्तं दुःखं भवति आधिदैविकम्। एवं लौकिक उपायेन दुःखनिवृत्तिः भवति। तद् पुनः तत्त्वानां विभागः क्रियते। प्रकृतिः विकृतिः इति। प्रकृतिः नाम यत् तत्त्वान्तरं सृजति। प्रकृतिः महतः उत्पादनं क्रियते खलु। विकृतिः नाम यत् जायते। एकादश इन्द्रियाणि कस्मात् अहङ्कारात् उत्पद्यते। पुनः पञ्चमहाभूतानि पञ्चतन्मात्रेभ्यः उत्पद्यन्ते। प्रकृतेः विकारः भवति विकृतिः। मूलप्रकृतेः विकारः महत्तत्त्वं भवति। महत्तत्त्वेः विकारः अहङ्कारः भवति। मूलप्रकृतिः अविकृतिः अस्ति। मूलप्रकृतिः कस्मादपि न उत्पद्यन्ते, अतः अविकृतिः अस्ति। महत् अहङ्कारः पञ्चतन्मात्राः प्रकृतिविकृतयः सन्ति। महदाद्याः प्रकृतिविकृतयः सप्त इति तत्र साङ्ख्यकारिकायाम् उच्यते। केवलविकृतयः 16 सन्ति। एकादश इन्द्रियसमूहं पञ्चमहाभूतानि च। पुरुषः अथवा आत्मा न प्रकृतिः न विकृतिः। तत्र साङ्ख्यदर्शने प्रमाणानि 3 वर्तन्ते। दृष्टम् अथवा प्रत्यक्षम्, अनुमानम्, आप्तवचनम् अथवा शब्दः, आप्तश्रुतिः, आगमः इति सर्वमुच्यते। सर्वं समानमेव। पुनः व्यक्त अव्यक्तयोः वैधर्म्यम्। यस्य उत्पत्तिकारणमस्ति व्यक्तं 23 तत्त्वानि, अव्यक्तं मूलप्रकृतिः इति मनसि स्मरणीयम्। तत्र व्यक्तं हेतुमदस्ति, अव्यक्तम् अहेतुमदस्ति। उत्पत्तिमत्वात् प्रलयशीलरूपेण व्यक्तम् अनित्यमस्ति, अव्यक्तं नित्यमस्ति। संसरणशीलरूपेण व्यक्तं सक्रियमस्ति, अव्यक्तं निष्क्रियमस्ति। बहुविधरूपेण व्यक्तम् अनेकमस्ति, अव्यक्तम् एकमस्ति। उत्पत्तिमत्वात् कारणे व्यक्तम् आश्रितमस्ति, अव्यक्तम् अनाश्रितमस्ति। लयं गच्छति इति व्यक्तं लिङ्गमस्ति, अव्यक्तम् अलिङ्गमस्ति। साङ्गरूपेण व्यक्तं सावयवमस्ति, अव्यक्तं निरवयवमस्ति। पराधीनरूपेण व्यक्तं परतन्त्रमस्ति, अव्यक्तं स्वतन्त्रमस्ति। पुनः व्यक्ताव्यक्तयोः साधर्म्यम्। त्रिगुण सत्वरज तमोगुणरूपाणि। अविवेकी विवेक्तुम् अशक्यं। विषयः सुखदुःखमोहतया भोग्यं। सामान्यं सर्वपुरुषेभ्यः समानम्। अचेतनमथवा जडः चैतन्यरहितं न चेतयति। एते गुणानि
व्यक्ततत्त्वेषु अपि वर्तते, मूलप्रकृति अव्यक्ततत्त्वे अपि वर्तते. प्रसवधर्मी अर्थात् तत्त्वसर्जनसामर्थ्यम्. एतत् विपरीतः पुरुषः. इदानीं ये त्रिगुणम् अविवेकी विषयः सामान्यम् अचेतनम् अथवा जडः प्रसवधर्मी. एतेषु गुणेषु व्यतिरिक्तः भवति पुरुषः अथवा द्युमान् अथवा ज्ञः. तथा च अव्यक्तसदृशः व्यक्तवत् अनेकः. पुरुषस्य गुणानि. पुरुषः कः इति चेत् अत्रिगुणं, विवेकी, अविषयः, असामान्यं, चेतनम्, अप्रसवधर्मी, हेतुमत्, नित्यं, व्यापी, निष्क्रियम्, अनेकः, अनाश्रितम्, अलिङ्गं, निरवयवं, स्वतन्त्रम्. एषः पुरुषः एतादृशः अस्ति. एवं साङ्ख्यतत्त्वानि इति विषयः समाप्तः. धन्यवादः.